ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्ता कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयम् इदानीं बहुव्रीहि समासप्रकरणे अग्रे पठामः। तत्र गतपाठे अस्माभिः बहुव्रीहि समासस्य आरम्भः कृतः, प्रकरणारम्भः कृतः। तत्र शेषो बहुव्रीहिः इति सूत्रं पठितं। तत्र को नाम शेषः इति विचारः कृतः। शेषपदार्थद्वारा च तत्र प्रथमान्त पदानां ज्ञानं भवति। प्रथमा विभक्तिः तत्र लभ्यते। अतः अनेकमन्य पदार्थे इत्यनेन सूत्रेण एकवाक्यतया अनेकं प्रथमान्तम् अनेकपदार्थे वर्तमानं समस्यते, सः बहुव्रीहिः भवति। तेनैव च सः बहुव्रीहिः अप्रथमा विभक्त्यर्थे भवति इति अपि विस्तरेण विचारः कृतः। अपि च समानाधिकरणानामेव पदानां बहुव्रीहिः भवति इति विचारः अस्माभिः दृष्टः। ततः परं तत्र द्वितीयार्थ बहुव्रीहि उदाहरणं दृष्टं। प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः इति इत्युदाहरणं द्वितीयार्थ बहुव्रीहेः उदाहरणं भवति। इदानीं वयं तृतीयार्थ बहुव्रीहेः उदाहरणं द्रक्ष्यामः। तृतीयार्थ बहुव्रीहेः उदाहरणे तत्र कथयति अग्रे ऊढरथो नड्वान् इति प्रयोगः कः अस्ति। ऊढरथः इति तस्य विग्रहः कथम् अस्ति। ऊढः रथः येन इति। तत्र ऊढः इत्यत्र वः प्रापणे इति धातोः क्तप्रत्ययः भवति। अतः तस्य तत्र रथ इत्यनेन सह समासः भवति। कथयति ऊढः रथः येन इति विग्रहः तावदेव। अत्र तदेव प्रातिपदिकसंज्ञा आदौ समासविधानं केन अनेकमन्यपदार्थे, यतः पदद्वयमपि प्रथमान्तं वर्तते। ऊढः इति प्रथमायां विभक्तौ वर्तते, रथः इत्यपि प्रथमायां विभक्तौ वर्तते। अतः समासः भवति अलौकिकविग्रहवेलायां। ततः प्रातिपदिकसंज्ञा सुबुलुक्। तत्र एकः विषयः अवश्यम् अत्र ज्ञातव्यः। प्रकृते पूर्वनिपातः कस्य नाम बहुव्रीहौ इति। तत्र एतावता अस्माभिः उपसर्जनसंज्ञकस्य पूर्वनिपातः भवति इति खलु पठितम्। तत्र उपसर्जन संज्ञकस्य पूर्वनिपातसन्दर्भे किन्नाम उपसर्जनम् इति चेत् प्रथमा निर्दिष्टं समासोपसर्जनम् इति खलु वयं ज्ञातवन्तः। तथा चेत् अनेकं प्रथमान्तं तत्र
अनेकमन्यपदार्थ इत्यनेन समासः क्रियते। तर्हि अनेकम् अन्यपदार्थ इत्यत्र अनेकम् इति पदं प्रथमान्तं वर्तते। तर्हि तेन प्रथमान्तपदेन बहुव्रीहि समासे विद्यमानानि सर्वाणि अपि प्रथमान्तपदानि उपसर्जनसंज्ञकानि भवन्ति इति खलु आयाति। तथा चेत् सर्वस्यापि उपसर्जनसंज्ञा प्रकृते लभ्यते एव खलु। तर्हि सर्वस्यापि उपसर्जनसंज्ञायां कस्य पूर्वनिपातः भवतु? किं यथा गत उदाहरणं निर्मितं साधितं, प्राप्तम् उदकं प्राप्तोदकम् इति वा अथवा उदकप्राप्तम् इति वा। यथा प्रथमान्तत्वं तु उभयोः अपि वर्तते, उभयोः अपि प्रथमान्तत्वात् तत्र पूर्वनिपाते कामाचारः स्यात्, परन्तु तथा नास्ति। अत्र वयम् अग्रे पठिष्यामः सप्तमी विशेषणे बहुव्रीहौ इति। तेन व्यधिकरण बहुव्रीहि समासोऽपि ज्ञाप्यते, अपि च सप्तम्यन्तं यद्भवति विशेषणपदं च यद्भवति तस्य पूर्वनिपातः भवति इत्यपि पूर्वनिपातव्यवस्थां वयम् अग्रे पठिष्यामः। सद्यः बहुव्रीहि समासे यद्विशेषणपदं वर्तते तस्य पूर्वनिपातः भवति इति बुद्धौ स्थापनीयम्। अथवा सप्तम्यन्तं पदं भवति, सद्यः सप्तम्यन्तं पदं न भवति इत्येव अस्माकं प्रचलति वार्ता। कुतः? यतः अनेकं प्रथमान्तम् इत्येव उक्तम्। अतः समानाधिकरणानामेव प्रकृते समासः भवति। परन्तु गतपाठे उक्तं नाम बहुव्रीहि समासस्य कश्चन अपरोऽपि भेदः भवति, व्यधिकरण बहुव्रीहिः। नाम तत्र क्वचित् सर्वाणि पदानि प्रथमान्तानि अपि न भवन्ति, क्वचित् पूर्वं पदं सप्तम्यन्तम् अपि उभयोः एकं पदं सप्तम्यन्तम् अपि भवितुम् अर्हति, एवं खलु। अतः तत्र अग्रे एकं सूत्रं पठिष्यते। सूत्रमय उक्तमेव सप्तमी विशेषणे बहुव्रीहौ इति। तत्र तस्य अर्थं पश्यामः यदि, तर्हि सप्तम्यन्तं विशेषणं च बहुव्रीहौ पूर्वं प्रयोज्यम् इति तस्य अर्थः भवति। सप्तम्यन्तस्य उदाहरणं तत्र भवति कण्ठे कालः, तत्र सप्तम्यन्तं कण्ठे इति भवति, तस्य पूर्वनिपातः भवति। विशेषणस्य पूर्वनिपातस्य उदाहरणानि तु वयं पठन्तः एव स्मः। अग्रे उदाहरिष्यते चित्रगुः, चित्रागावः यस्य सः चित्रगुः, अतः चित्रशब्दस्य तत्र पूर्वनिपातः भवति। पुनः अग्रे इतोपि पठिष्यते सर्वनामसङ्ख्ययोरुपसङ्ख्यानं, नाम सर्वनामसङ्ख्यावाचकस्य पूर्वनिपातः भवति, अपि च संख्यावाचकस्य पूर्वनिपातः भवति। क्व बहुव्रीहौ। अपि च निष्ठा इति एकं पठिष्यते अन्ते, निष्ठान्तस्य पूर्वनिपातः भवति, क्वचित् परे अपि भवति, जातिकालसुखादिभ्यः परा निष्ठा इति। अपि च वाहिताग्न्यादिषु इत्यादिषु विकल्पेन तत्र पूर्वनिपातव्यवस्था अपि अस्माभिः अग्रे पठिष्यते। विशेषेण यदि कश्चन नियमः स्यात् सः वयं मध्ये एव पठिष्यामः। अतः पूर्वनिपातविषये सामान्येन सद्यः विशेषणपदं यद् वर्तते तस्य वयं पूर्वनिपातं कुर्मः इति। वस्तुतः अस्मिन् समये सापि व्यवस्था वक्तव्या इति अत्र ग्रन्थकारस्य तत्र अभावस्तु न कथयितुं शक्यते, यतः वक्ष्यति, परन्तु सद्यः अस्माभिः तद् परम्परया वा अथवा गुरुमुखात् वा श्रुत्वा तत्सूत्रं सद्यः अत्रैव किञ्चित् विचारणीयं भवति। विशेषणं पदं यद्वर्तते तस्य पूर्वनिपातः, अपि च सप्तम्यन्तं यद्भवति तस्य पूर्वनिपातः भवति। क्वचित्
सप्तम्यन्तस्य पूर्वनिपातः नापि भवति। यथा व्यधिकरणबहुव्रीहौ उदाह्रियते किं चक्रं पाणौ यस्य सः चक्रपाणिः इति वदामः। तत्र सप्तम्यन्तस्य पूर्वनिपातः नापि न भवति। तत्र सप्तम्यन्तं परे एव दृश्यते, चक्रपाणिः इत्येव वदामः, पाणिचक्रः इति न वदामः। तर्हि तत्रापि अस्ति विशिष्टा व्यवस्था। तां व्यवस्थामपि वयं तत्र अग्रे पठिष्यामः। प्रहरणार्थेभ्यः परे निष्ठा सप्तम्यौ इति वार्तिकं पठिष्यते। दण्डपाणिः, चक्रपाणिः इत्यादि तत्र सेत्स्यति। क्वचित् तत्र क्वचिन्न इति उच्यते। तत्र विवृतासिः इति सर्वमपि विस्तरेण वयं पूर्वनिपातव्यवस्थामपि पठिष्यामः प्रकरणान्ते प्रायशः। सद्यः तु बहुव्रीहौ समस्यमानपदयोः मध्ये यद् विशेषणपदं वर्तते तस्य विशेषणपदस्य पूर्वनिपातः भवति। यतः प्राप्तम् उदकम् इत्यत्र उदकम् इत्यस्य प्राप्तम् इति विशेषणं भवति, तस्य पूर्वनिपातः। एवमेव ऊढः रथः येन, अत्र तृतीयार्थबहुव्रीहिः वर्तते अग्रिम उदाहरणे। अतः तृतीयार्थबहुव्रीहौ प्रकृते तदेव ऊढः इति विशेषणपदं तस्य पूर्वनिपातः भवति। कस्य? रथस्य। निष्पन्नं तु समस्तपदम् अनड्वान् इत्यस्य विशेषणं भवति खलु। अनड्वान् नाम वृषभः इत्यर्थः, अनडुः इति भवति खलु। तर्हि ऊढसु रथसु इत्यवस्थायाम् अनेकमन्यपदार्थ इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुकु ऊढरथ समासः। तत्र अनड्वान् इति अनडुः शब्दः इति पुल्लिङ्गे भवति इति कृत्वा बहुव्रीहौ निष्पन्नस्य समस्तपदस्य ऊढरथ इत्यस्यापि पुल्लिङ्गत्वं भवति। पुल्लिङ्गत्वात् सुसस्यरुक्तविसर्गे ऊढरथः इति। एवञ्च तृतीयार्थबहुव्रीहि समासस्य इदम् उदाहरणं भवति। अन्यपदार्थः वर्तते अनड्वान्, परन्तु सः प्रकृते बहुव्रीहिः कीदृशः नाम तृतीयार्थबहुव्रीहिः वर्तते। तत् कथं ज्ञायते? विग्रहे येन इति शब्दश्रवणेन। ऊढः रथः येन, तत्र तृतीयायाः अर्थः कः? तृतीयायाः अर्थश्च अस्माभिः विभक्त्यर्थप्रकरणे स्फुटीकृतः। संगतिमादाय ततः कश्चन तृतीयायाः अर्थः अत्र ज्ञातव्यः। एवं किल कर्तृ तृतीया इति भाति, येन ऊढः। अस्तु, तत्र अग्रे वयं पश्यामः। चतुर्थ्यर्थबहुव्रीहिं पश्यामः। तदेव व्याख्याता कथयति। अथ चतुर्थ्यर्थबहुव्रीहिमुदाहरति। उपहृतपशुरुद्रः इति। उपहृतः पशुः यस्मै इति विग्रहः क्रियते। अत्र पशोः विशेषणम् उपहृतः इति, अतः तस्य पूर्वनिपातः। सुब्लुक् समास विधानात् परं प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं विधाय उपहृतपशु इति आयाति। उपहृतपशु सुसस्यरुक्तविसर्गे उपहृतपशुः इति भवति। उपहृतपशुरुद्रः इत्यत्र तु उपहृतपशु इति शब्दस्य द्विवचनान्तं तु न। कुतः? यतः तत्र सन्धिकार्य वशात् दीर्घः ऊकारः श्रूयते। उपहृतपशु सुरुद्रः, उपहृतपशु स रुद्रः, उपहृतपशु रुद्रः। रु इत्यस्य र इति अवशिष्यते। रोरि इत्यनेन रेफस्य लोपः भवति। ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घस्तत्र भवति। अतः उपहृतपशुरुद्रः इति लभ्यते। अग्रे कथयति अथ पञ्चम्यर्थबहुव्रीहिमुदाहरति। अधुना पञ्चम्यर्थबहुव्रीहेः उदाहरणं भवति।
उद्धृतौदनास्थालीति। कथं तस्य विग्रहः? उद्धृतः ओदनः यस्याः इति बहुव्रीहिः। स्थाली नाम पात्रविशेषः। यस्यां तण्डुलः पच्यते अथवा ओदनः पच्यते, तत्र वयं भोजनाय यस्याः स्थाल्याः अन्नम् अथवा ओदनं निष्कास्य स्थाल्यां स्थापयामः, तन्निष्कासनम् उद्धरणक्रिया इत्युच्यते। उद्धरणं नाम स्थालीतः निष्कासनम्। तर्हि उद्धृतः ओदनः यस्याः, अत्रापि उद्धृत इति तत्र निष्ठान्तं वर्तते, अतः तस्य पूर्वनिपातः भवति। इमानि गत उदाहरणेषु सर्वत्र इमानि निष्ठान्तानि अपि वर्तन्ते, नाम क्तप्रत्ययान्तानि वर्तन्ते। प्राप्त क्तप्रत्ययः वर्तते, ऊढः इत्यत्रापि क्तप्रत्ययः वर्तते, उपहृत इत्यत्रापि क्तप्रत्ययः वर्तते, उद्धृत इत्यत्रापि क्तप्रत्ययः वर्तते। अतः निष्ठा इत्यनेन पूर्वनिपात व्यवस्था ज्ञातव्या। विशेषणत्वेन मया पूर्वनिपातः अत्र उक्तः। तत्र विशेषणत्वं क्तान्तानां सामान्येन भवति इति वक्तुं शक्यते। तत्र अस्ति कश्चन विचारः, सोऽपि विचारः अग्रे स्फुटीभविष्यति। नाम क्तान्तानां विशेषणत्वं भवति मानवा इति। अस्तु, ततश्च कथयति अथ पञ्चम्यर्थबहुव्रीः हेतु दृष्टमेव। तत्र उद्धृतः ओदनः यस्याः, अतः स्थाली तत्र स्त्रीलिङ्गे वर्तते इति कृत्वा उद्धृतोदना इति उद्धृतोदनशब्दात् तापि सति उद्धृतौदना इति। उद्धृत ओदना इत्यत्र वृद्धिः खलु भवति एचि परतः, अवर्णात् एचि परतः। अतः उद्धृतौदना इति भवति। स्त्रीत्वात् टापि उद्धृतौदना स्थाली इति रूपं सिद्ध्यति। अग्रे कथयति अथ षष्ठ्यर्थबहुव्रीहिमुदाहरति। पीताम्बरः हरिरिति पीतम् अम्बरं यस्य इति विग्रहः। एवं किल? तर्हि प्रकृते षष्ठ्यर्थबहुव्रीहिः वर्तते यस्य इति श्रवणात् खलु। प्रकृते पीतशब्दस्य पूर्वनिपातः पीताम्बरः इति भवति। एवं खलु। विशेष्यानुसारं विशेषणं तत्र भवतु नाम समस्यमानपदानि नपुंसकलिङ्गे अथवा लिङ्गान्तरे वा। विशेष्यस्य यल्लिङ्गं तदेव लिङ्गं विशेषणस्यापि बहुव्रीहि समासनिष्पन्नस्य इत्यर्थः। अग्रे कथयति अथ सप्तम्यर्थबहुव्रीहिमुदाहरति। किं? वीरपुरुषको ग्रामः। कथं विग्रहः? वीराः पुरुषाः यस्मिन् इति विग्रहः। वीरपुरुष तत्र समासान्तप्रत्ययः अग्रे पठिष्यते। शेषाद्विभाषा इति कपू इत्यनेन समासान्तप्रत्ययः कप् विधीयते। अतः वीरपुरुषकः ग्रामः सन्धिवशात् वीरपुरुषको ग्रामः इति उदाहरणं भवति। वीराः पुरुषाः पश्यन्तु, पुरुषशब्दस्य विशेषणशब्दः विशेषणमस्ति वीराः। अतः वीरशब्दस्य पूर्वनिपातः भवति वीरपुरुषः। पुरुषवीरः इति तु न कथयामः। कुतः? यतः विशेषणपदं वीर इति वर्तते। वीरपुरुषः ग्रामः इति उच्यते। कप् समासान्तः कप् इति प्रत्ययस्तु पठिष्यते अग्रे। कथयति अत्र कर्मादीनां समासेन अभिहितत्वात् प्रथमैव। एवं किल? तत्र स्मरेयुः भवन्तः कारकप्रकरणे अनभिहिते कर्मणि द्वितीया इत्यत्र प्रतिपाद्यते किम्? प्रायेण तिङ्कृतद्धितसमासैः अभिधानं भवति।
तत्रापि समासपक्षे बहुव्रीहेः एव उदाहरणम् अस्माभिः दृष्टमासीत्। अतः प्रकृते समस्तपदेन कर्मादीनाम् अभिहितत्वात् समासाः ये कृताः तेषां कर्मादीनाम् अभिहितत्वात् तत्र प्रथमा एव भवति। अनभिहितेषु कर्मादिषु खलु तत्र द्वितीयादयः भवन्ति। अभिहितेषु कर्मादिषु तु प्रथमा एव भवति। यथा पश्यन्तु, इदानीम् एकैकं पश्यन्तु, इतोपि विषयः स्पष्टः भविष्यति। प्राप्तम् उदकं यं ग्रामं सः प्राप्तोदकः ग्रामः। अत्र कर्म कः? ग्रामः वर्तते। कर्म किं? ग्रामः वर्तते। सः समासेन अभिहितः, अतः द्वितीया न भवति, परन्तु प्रथमैव भवति। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यनेन प्रातिपदिकार्थे प्रथमा एव भवति इत्यर्थः। एवमेव ऊढः रथः येन, एवं खलु। तर्हि प्रकृते अपि येन रथः ऊढः, सः कः? अनड्वान् इति। प्रकृते अनड्वान् यदि कारणत्वेन स्वीक्रियमाणः वर्तते रथस्य वहने, अथवा स्वयं तु सः न वहति इति कृत्वा कर्तृत्वं तस्य न स्यात्, करणत्वमेव स्यात्। करणत्वं यदि स्वीकृतं तर्हि करणरूपः अनड्वान्, तस्य च समासपदेन केन? ऊढरथ इत्यनेन उक्तत्वात् तत्र तृतीया न भवति, परन्तु प्रथमा एव भवति। कुतः? कर्तृकरणयोस्तृतीया इत्यनेन अनुक्ते कर्तरि अनुक्ते करणे एव च तृतीया विभक्तिः भवति इत्यर्थः। एवं सर्वत्र रुद्रः तत्र सम्प्रदानं वर्तते, परन्तु चतुर्थ्यर्थः खलु सः सम्प्रदानं रुद्रः। तत्र चतुर्थी न भवति। कुतः? उपहृतपशुः इत्यनेन उक्तत्वात्, अतः प्रथमा एव भवति। एवमेव अपादानं वर्तते स्थाली, परन्तु तत्र पञ्चमी न भवति। कुतः? उद्धृतौदना इति समासपदेन स्थाल्याः उक्तत्वात्। अनुक्ते एव अपादाने खलु तत्र पञ्चमी भवति। एवमेव तत्र पीताम्बरः हरिः, प्रकृते तु सम्बन्ध षष्ठीं प्रबाध्य प्रथमा एव भवति। परन्तु षष्ठ्याः विषये अपि उक्तत्वम् अथवा अनुक्तत्वविचारः प्रवर्तते वा, अथवा षष्ठ्यर्थे एषा प्रथमा वा इति वक्तव्यम्। तत्र प्रथमा विभक्ति हरिः इत्येव भवति। सम्बन्धरूपस्य हरेः समस्तपदेन पीताम्बर इत्यनेन उक्तत्वात्। परन्तु षष्ठ्याः सन्दर्भे तत्र अनभिहितेति प्रायः न सम्बध्यते इति अहं स्मरामि। एकवारं द्रष्टव्यं तदपि। अत्र तु अस्ति क्व वीरपुरुषकः ग्रामः। ग्रामः अधिकरणम्। कीदृशे अधिकरणे सप्तमी भवति? अनुक्ते अधिकरणे एव सप्तमी भवति, परन्तु प्रकृते तु अधिकरणम् उक्तं जातं केन? वीरपुरुषकः इति समासपदेन। अतः तत्र उक्तत्वात् प्रथमा एव भवति, सप्तमी न भवति। अतः वीरपुरुषको ग्रामः इत्येव उच्यते, वीरपुरुषको ग्रामे इति न उच्यते। एवं रीत्या भाष्ये सिद्धान्तितस्य कृत्तद्धितसमासैः परिसङ्ख्यानम् इति नाम एतैरेव अभिधानत्वं भवति। अतः प्रकृते समासेन अभिधानवशात् तत्र सर्वत्र प्रथमा एव भवति। अतः उक्तवान् व्याख्याता यत् अत्र कर्मादीनां समासेन अभिहितत्वात् प्रथमैव। अग्रे कथयति
प्रथमार्थे तु नेति एतावता अस्माभिः द्वितीयार्थादारभ्य सप्तम्यर्थे द्वितीयादीनाम् अर्थाः कर्मादयः तेषु अर्थेषु एव तत्र बहुव्रीहि समासस्य उदाहरणं दृष्टम् प्रथमार्थे तु न भवति इति ह्यः अपि चर्चितम् अधुना मूलकारेण स्वयम् अपि उच्यमानं वर्तते प्रथमार्थे तु नेति इत्युच्यते कथं तत्र उदाहरणं वृष्टे देवे गतः वृष्टे देवे यः गतः अतः तत्र प्रथमार्थे बहुव्रीहिः न भवति इति अस्माभिः सिद्धान्तितमेव पूर्वं तच्च शेषग्रहणसामर्थ्यात् लभ्यते इत्युक्तमेव अतः वृष्टे देवे यः गतः सः वृष्टदेवः न भवति अतः तत्र बहुव्रीहि समासः न भवति कथयति अग्रे अन्यपदार्थशब्देन प्रथमान्तातिरिक्त द्वितीयाद्यन्तार्थस्यैव विवक्षितत्वात् इति भावः अन्यपदार्थशब्दः गृहीतः खलु अनेकमन्यपदार्थे इत्यत्र प्रथमान्तातिरिक्त द्वितीयान्तार्थस्यैव तत्र प्रथमान्तानां तु तत्र समस्यमानपदेषु अन्तर्भावः भवति नाम प्रथमान्तानि समस्यमानपदानि भवन्ति अतः अन्यपदार्थे तेषाम् अन्तर्भावः न भवति प्रथमान्तानाम् अतः तेनैव ज्ञायते यत् द्वितीयाद्यन्तार्थेष्वेव तत्र बहुव्रीहि समासः भवति अतः प्रकृते तु बहुव्रीहि समासः प्रथमार्थे तु न भवति इति अग्रे कथयति व्यधिकरणानामपि न मूले कथयति खलु व्यधिकरणानामपि न भवति सामान्येन अयमेव सिद्धान्तः यत् व्यधिकरणानां न भवति विशेषेण व्यधिकरणानां समासः अग्रे वक्ष्यते अपवादरूपः स च प्रतिपादयिष्यते सप्तमी विशेषणे बहुव्रीहौ इति ज्ञापकद्वारा एव प्रतिपादयिष्यते तद् वक्ष्यते सामान्येन तु बहुव्रीहिः सामानाधिकरण्ये सत्येव अनेकं प्रथमान्तं सामानाधिकरण्ये सत्येव लभ्येत अन्यथा कथम् अतः व्यधिकरणे सति तु इदं न भवति इत्यर्थः कथम् अयं सिद्धान्तः अनेकं प्रथमान्तम् इत्युक्तेः इति भावः अतः पञ्चभिः भुक्तम् अस्य पञ्चभुक्तः इति तु न भवति कुतः पञ्चभिः इति तत्र तृतीयान्तं भुक्तम् इति प्रथमान्तम् अतः व्यधिकरणत्वं जायते विभक्तिभेदात् व्यधिकरणत्वं जायते अतः व्यधिकरणत्वात् प्रकृते समासो न भवति इत्यर्थः एवम् एतावान् विचारः प्रवृत्तः अधुना अग्रे वार्तिकं वर्तते वार्तिकम् एवम् प्रादिभ्यः धातुजस्य वाच्यो वाचोत्तरपदलोपः इति वार्तिके प्रादिभ्यः इति पञ्चम्यन्तं प्र आदौ येषां ते प्रादयः तेभ्यः प्रादिभ्यः ततश्च वाच्यः धातुजस्य धातुना जायते इति धातुजः तस्य धातुजस्य वाच्यः वाच्यो वाचोत्तरपदलोपः नाम उत्तरपदलोपः विकल्पेन वक्तव्यः उत्तरपदलोपः वा वाच्यः एवं वा तत्र अन्वयः कर्तव्यः एवं किल कः वार्तिकार्थः कथयति व्याख्याता किं प्रादिभ्यः परं यद्धातुज प्रकृतकप्रथमान्तम् प्रादिभ्यः परं
परे तादृशः शब्दः पठितः यः धातुजः नाम धातुना जायते नाम धातुना सह कस्यचित् प्रत्ययस्य योजनेन यस्य निर्माणं जायते शब्दस्य तादृशः शब्दः यदि प्रादिभ्यः परः पठितः भवति स च प्रथमान्ततां भजेत तस्य अन्येन प्रथमान्तेन बहुव्रीहिः वाच्यः तादृशस्य अन्येन समर्थेन सुबन्तेन सह अथवा अन्येन प्रथमान्तेन सह बहुव्रीहि समासः वाच्यः अवगतं किल प्रादिषु कश्चन एकः तस्मात् परे कश्चन धातुजः शब्दः भवतु उदाहरणे विशेषेण स्पष्टी भविष्यति तादृशस्य प्रादिपूर्वस्य धातुजस्य प्रथमान्तस्य अन्येन प्रथमान्तेन सह समासः भवति खलु बहुव्रीहि समासः वक्तव्यः परन्तु तत्र कथयति तत्र बहुव्रीहौ प्रादिभ्यः परस्य उत्तरपदस्य धातुजस्य लोपश्च विकल्पेन वाच्यः इत्यर्थः अतः यः धातुजः अस्ति नाम प्रादिभ्यः परः यः धातुजः वर्तते प्रथमान्तः तस्य धातुजस्य विकल्पेन लोपः अपि वक्तव्यः नाम लोपः भविष्यति एकस्मिन् पक्षे लोपः भविष्यति अपरस्मिन् पक्षे सः धातुजः लोपं न प्राप्स्यति समासे तस्य श्रवणं भविष्यति इति वार्तिकस्य अर्थः कथयति अत्र बहुव्रीहिः इत्यनुवादः बहुव्रीहि समासस्य तु अनुवादमात्रं प्रकृते वर्तते समासः तु अनेकमन्यपदार्थे इत्यनेनैव सिद्ध्यति लोपस्य एव विधिः विशेषण प्रकृते लोपस्य एव विधिः क्रियमाणः वर्तते नाम समासः वाच्यः परन्तु सः समासः तत्र कस्यां स्थितौ कस्य वाच्यः अपि च लोपः तत्र वक्तव्यः धातुजस्य लोपस्य एव अत्र कार्यम् एतेन सूत्रेण उच्यमानं वर्तते समासं तु यद् उच्यमानं वर्तते समासः तु यः उच्यमानः वर्तते वाच्यः इत्यादि पदेन सः तु अनुवादमात्रताम् एव भजते अनुवादः नाम उक्तमेव विषयं पुनः कथयद्वर्तते वार्तिकम् उक्तः विषयः कः अनेकं प्रथमान्तं समस्यते इति अन्यपदार्थे अतः वार्तिकेन तु लोपस्य एव विधिः क्रियमाणः अस्ति इति किम् उदाहरणम् उदाहरणे स्फुटः भविष्यति विषयः प्रपतितपर्णः इति साधनीयम् अस्ति तत्र प्रकृष्टं पतितं प्रपतितम् आदौ प्रादिभ्यः परः धातुजः यः अस्ति तस्य साधना कर्तव्या नाम तस्य सिद्धिः प्रक्रिया च द्रष्टव्या ततः परं तस्य अन्येन प्रथमान्तेन समासः विधास्यते प्रकृष्टं पतितं नाम प्रकृष्टतया पतितम् अथवा प्रकृष्टं पतितं प्रपतितं तत्र पश्यन्तु प्र उपसर्ग पूर्वकात् पतितम् इति यत् अग्रे पठितं तत् पतिते सः पतिते इति शब्दः धातुजः वर्तते कुतः पत् इति धातोः क्तप्रत्ययः क्रियते क्तप्रत्यये सति पतिते इति प्रयोगः सिद्ध्यति अतः पतिते इति धातुजः शब्दः वर्तते कुतः पतधातोः पतृ इति धातोः क्तप्रत्यये सति तस्य सिद्धिः जाता इत्यतः तत्र प्र अपि च पतित अनयोः आदौ समासः कर्तव्यः केन प्रादयोः गताद्यर्थे प्रथमया इत्यनेन प्रादिसमासः आदौ कर्तव्यः स च तत्पुरुषः एवं खलु अतः प्रपतित इति शब्दः सिद्धः इदानीं प्रपतितं पर्णं यस्मात् इति पञ्चम्यर्थे बहुव्रीहिः वक्तव्यः एवं खलु तर्हि तत्र
प्रकृतवार्तिकेन प्रादिभ्यो धातुजस्य वाच्यः वाचोत्तरपदलोपः प्रपतितं पर्णं यस्मात् इति लौकिकविग्रहः अलौकिकविग्रहः प्रपतितसु पर्णसु इति समासः अनेकमन्यपदार्थे अपि च ततः परं प्रातिपदिकसंज्ञा सुबलुक् प्रपतिति निष्ठान्तस्य पूर्वनिपातः अपि च प्रकृतवार्तिकेन पतित इति शब्दस्य विकल्पेन लोपः यस्मिन् पक्षे लोपः भविष्यति तत्र प्रपर्ण इत्येव लप्स्यते। अतः प्रपतितपर्णः प्रपर्णः यत्र पतित इत्यस्य लोपः भवति तत्र प्रपर्णः इति पदं लभ्यते बहुव्रीहौ। यत्र पतित यस्मिन् पक्षे वार्तिकेन अस्य लोपः न भवति तस्मिन् पक्षे पतित इत्यस्य श्रवणं यथावत् भवति। अतः प्रपतितपर्णः इत्यपि प्रयोगः सिद्ध्यति खलु। अतः प्रपतितं पर्णं यस्मात् सः प्रपतितपर्णोऽपि भवति प्रपर्णोऽपि भवति इत्यर्थः। अग्रे व्याख्याता अपि कथयति प्रपतितेति पूर्वपदे धातुजस्य उत्तरपदस्य लोपे रूपं किं प्रपर्णः इति। यत्र लोपः न भवति तत्र प्रपतितपर्णः इत्यपि अवगन्तव्यम्। अस्तु। एवं तर्हि अस्य वार्तिकस्य एकम् उदाहरणं दृष्टम्। एवमेव अन्यानि अपि उदाहरणानि वयं निर्मातुं शक्नुमः, वक्तुं शक्नुमः। अस्तु। अस्मिन्नेव सन्दर्भे नाम प्रकृते उत्तरपदलोपः कृतः अस्माभिः बहुव्रीहौ उत्तरपदलोपव्यवस्था एषा। तत्र तत्पुरुषे उत्तरपदलोपव्यवस्था तु अस्माभिः पार्थिवादीनाम् उत्तरपदलोपस्योपसङ्ख्यानम् इत्यादिभिः वार्तिकैः दृष्टा एव उत्तरपदलोपव्यवस्था। प्रकृते बहुव्रीहौ अपि उत्तरपदलोपव्यवस्था भवति। तस्य प्रथमः प्रकारः पठितः। द्वितीयः प्रकारः वर्तते नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति। नयः पञ्चम्यन्तम् अस्त्यर्थानाम् अस्त्यर्थे अस्ति अर्थः अस्ति येषां ते अस्त्यर्थाः तेषाम् अस्त्यर्थानां वाच्यः नाम बहुव्रीहि समासः वाच्यः वाचोत्तरपदलोपः विकल्पेन च उत्तरपदलोपः नाम उत्तरपदस्य लोपः वक्तव्यः। अत्रापि किञ्चित् गतवार्तिकेन यथा यथा समासः कृतः यथा यथा च उत्तरपदलोपः कृतः तत्सर्वं समानं वर्तते। परन्तु प्रकृते प्रादयः न सन्ति परन्तु नञ् अस्ति। नयः च परे धातुजाः न सन्ति अपि तु विद्यमानार्थकाः शब्दाः वर्तन्ते। एवं किल। अतः तत्र विद्यमानार्थकानां शब्दानां विकल्पेन लोपः भविष्यति। एकस्मिन् पक्षे भविष्यति अपरस्मिन् पक्षे न भविष्यति। किं कथयति व्याख्याता नयः परेषाम् अस्त्यर्थवाचिनां सुबन्तानाम् उत्तरपदस्य लोपे रूपम् सुबन्ता किम् पुनः पठामि नयः परेषाम् अस्त्यर्थवाचिनां सुबन्तानाम् बहुव्रीहिः वाच्यः सुबन्तानाम् अन्येन पदेन सह इत्यपि तत्र योज्यते चेत् स्पष्टता भवति। अन्येन पदेन सह लोपः वक्तव्यः। तत्र अस्त्यर्थवाचिनाम् उत्तरपदभूतानां लोपश्च वा वक्तव्यः नाम विकल्पेन वक्तव्यः इत्यर्थः। प्रकृतेपि बहुव्रीहि समासस्य अनुवाद एव। सः समासः तु अनेकमन्यपदार्थे इत्यनेनैव सिद्ध्यति। विशेषविधानं तु प्रकृते अपि लोपविधिः इति पूर्ववत् ज्ञातव्यम्। अस्तु।
किमुदाहरणम् इति चेत् अविद्यमानपुत्रः इति एकम् उदाहरणम्, अपुत्रः इति च द्वितीयम् उदाहरणम्। न विद्यमानः इति नै समासः भवति, न लोपो नयः इत्यनेन नकारस्य लोपः भवति। अतः अविद्यमानशब्दः नै तत्पुरुषसमासविधानद्वारा सिद्ध्यति अविद्यमान इति। ततः विग्रहः क्रियते। अविद्यमानः पुत्रः यस्य, षष्ठ्यर्थे बहुव्रीहिः वर्तते। अतः अविद्यमानसु पुत्रसु समासः प्रातिपदिकसंज्ञा सुकुलुक अविद्यमान पुत्र इत्यवस्थायाम्। पश्यन्तु, नै अस्ति अ, नाम तत्र नकारस्य लोपः जातः, नै तत्र अरूपेण श्रूयते। तस्मात् परः अस्त्यर्थः कः? विद्यमानः इति अस्त्यर्थः वर्तते, वर्तते विद्यते। अतः अस्त्यर्थः विद्यमानः इति अस्ति। तस्य विकल्पेन लोपः। तदेव कथयति व्याख्याता अग्रे, अस्त्यर्थक विद्यमान शब्दस्य लोपे रूपम्। केन? नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इत्यनेन वार्तिकेन। अतः तस्य लोपे सति अपुत्रः इति उदाहरणं सिद्ध्यति किल। पक्षे यत्र लोपः न भवति तत्र सः अस्त्यर्थः विद्यमान इति शब्दः यथावत् श्रूयते। अतः तत्र कथयामः अविद्यमानः पुत्रः इत्यपि प्रयोगः भवति। कथयति तदेव। अत्रापि बहुव्रीहिः इत्यनुवादः। बहुव्रीः इति अनुवादमात्रमेव, पुनः कथनम् एव। वस्तुतः अनेकवन्यपदार्थे इत्यनेनैव बहुव्रीहि समासः जायमानः वर्तते। कुतः? सर्वस्यापि पदस्य प्रथमान्तत्वात् इत्यर्थः। एवं किल। तर्हि वार्तिकद्वयस्य एतावान् विषयः वर्तते। एवमेव एतद् व्याजेन अन्यानि, नाम एतानि उदाहरणानि अथवा एतान् नियमान् दृष्ट्वा अन्यानि अपि उदाहरणानि अस्माभिः चिन्तनीयानि, अपि च व्यवहारपथम् आनेयानि। एवं किल। अग्रे तत्र उच्यते अव्ययानाञ्च। तत्र फुट्नोट् ददाति, पादटिप्पणीं ददाति व्याख्याता। सम्पादकः पादटिप्पणीं ददाति। किं कथयति? अव्ययानाम् इत्यारभ्य अस्ति क्षीरादयश्च इत्येतत्पर्यन्तः पाठः बहुत्र नोपलभ्यते। नाम बहुषु ग्रन्थेषु अयं पाठः न लभ्यते। अयं पाठः प्रक्षिप्तः अपि भवितुम् अर्हति इति एषः सम्पादकः कथयति। नाम कुतः? इतः आरभ्य अव्ययानाञ्च उच्चैर्मुखः इत्यतः पश्यन्तु, तत्र द्वित्राः पङ्क्तीः उल्लङ्घ्य अग्रे गच्छामश्चेत् तत्र अस्ति क्षीरादयः, अस्ति इति विभक्तिप्रतिरूपकम् अव्ययम्, अस्ति क्षीरादौः। एतावान् पाठः सिद्धान्तकौमुद्याः बहुत्र नापि लभ्यते इति कथयन्नस्ति। परन्तु अस्य विषयस्य पुष्टिः एकवारं शेखरं दृष्ट्वा वयं कर्तुं शक्नुमः। यदि शेखरे एतत् पाठानुसारं व्याख्यानं कृतमस्ति तर्हि अयं पाठः प्रक्षिप्तः न इति वक्तुं शक्यते। प्रादिभ्यः इति उक्तम्। अस्ति इत्यस्य तिङन्तत्वेन सुवित्यनुवृत्तेन समासोऽनस्य अद्यताः विभक्तीति। नैव अस्ति। अस्ति क्षीरा इत्यत्र अस्तीति विभक्तिप्रतिरूपकम् अव्ययम् इत्यत्र नागेशेन कृतः अस्ति विचारः। विद्यमानक्षीरा इत्युदाहरणम् खलु। निपातनादिति
ततः स्त्रियाः पुंवद् भाषितीति सूत्रस्य अग्रे अपि च सूत्रस्य आरम्भः नागेशेन कृतः। नाम प्रकृते सम्पादकः रामलाल कपूर ट्रस्टतः यत् सम्पादनं जातं वर्तते, बालमनोरमा तत्त्वबोधिनी संहितायाः सिद्धान्तकौमुद्याः, तत्र सम्पादकेन उच्यमानं वर्तते। इतः आरभ्य नाम अव्ययानाञ्च इत्यतः आरभ्य अस्ति क्षीरादयश्च एतावत्पर्यन्तः पाठः क्वचित् पुस्तकेषु न दृश्यते। परन्तु नागेशेन अस्ति क्षीरादयः इत्यत्र कश्चन विचारः उपस्थापितः वर्तते। अतः अयं पाठः नागेशसमये अपि आसीदेव, अपि च अयं पाठः अन्यत्र न दृश्यते इति नागेशद्वारा तु नोच्यमानं वर्तते। अतः अपि च बालमनोरमाकारः अपि एतं विषयं न कथयति। तथापि क्वचित् पुस्तकेषु आधुनिकेषु वा सम्पादकेन अयं पाठः न दृष्टः स्यात् इति कृत्वा तेन यथा दृष्टं तथा उक्तं। वयं तु सद्यः अयं पाठः अस्ति इति मत्वा पठामः अग्रे। अस्तु, किं कथयति? अव्ययानाञ्च इति वचनम् उच्यमानं वर्तते। बहुव्रीहि वाच्यः इत्यर्थः। अव्ययानि यानि सन्ति तेषाम् अव्ययानामपि तत्र बहुव्रीहि समासः वक्तव्यः इत्यर्थः। नाम तानि मानि अव्ययानि तत्र समस्यन्ते, प्रथमान्तेन समस्यन्ते। यद्यपि अव्ययानामपि प्रथमान्तं भवितुमर्हति वा, भवितुमर्हत्येव खलु। अतः अनेकमन्यपदार्थे इत्यनेनैव समासः कुतः न उच्येत? भवतु, पश्यामः। बहुव्रीहिर्वाच्यः इति शेषः। उदाहरणं किं दत्तम्? उच्चैर्मुखः इति। कथं तत्र विग्रहः? उच्चैः मुखं यस्य सः उच्चैर्मुखः। कुतः एतस्य वचनस्य अपेक्षा इति चेत् तत् कथयति। उच्चैः इत्यस्य अधिकरणशक्तिप्रधानतया सप्तम्यन्तत्वेन प्रथमान्तत्वाभावात् अप्राप्ते बहुव्रीहौ वचनम्। एवम् उच्चैः इति यद् अव्ययं वर्तते तद् अधिकरणशक्तिप्रधानम् अव्ययं वर्तते। अतः अधिकरणशक्तिः तत्र वर्तते, अथवा अधिकरणत्वम् उच्चैः यदि वर्तते तर्हि तु तत्र सप्तमी अस्ति वस्तुतः। अव्ययादाप्सुपः इत्यनेन सप्तम्याः लुक् भवति, सः विषयः भिन्नः। परन्तु सप्तम्यन्तं तस्य अङ्गीकर्तव्यं। कस्य? उच्चैः इति अव्ययस्य। सकारान्तं तत् अव्ययं भवति, सकारस्य सन्धिकार्यवशात् उच्चैः इति श्रूयते, सस्य ऋत्वे विसर्गे इति कृत्वा। अतः अनेकमन्यपदार्थे इत्यनेन सिद्धिः न भवति। कुतः? उच्चैः इत्यस्य सप्तम्यन्तत्वात्। अतः प्रकृते अव्ययानाञ्च इति वचनेन तत्र बहुव्रीहिः वक्तव्यम्, बहुव्रीहिसमासः वक्तव्यः इत्यर्थः। इमानि च वचनानि भाष्ये अपि स्युः, अतः भाष्यमपि एकवारं द्रष्टव्यम्। यतः वार्तिकत्वेन तत्र निर्देशः न कृतः वर्तते, तथापि एकवारं भाष्ये कदाचित् वार्तिकत्वेन अथवा सामान्यविचारत्वेन निर्देशः कृतः अस्ति वा न वा इति द्रष्टव्यम् एकवारम्। सप्त अधिकरणशक्तिप्रधानम् उच्चैः इति तत्र सप्तम्यन्तता तस्य गम्यते इति चेत् सप्तमे विशेषणे बहुव्रीहौ इति अग्रे पठिष्यमाणविधानेन सप्तम्यन्तस्य उच्चैः इत्यस्य पूर्वनिपातः अत्र अवगन्तव्यः। अतः तत्र उच्चैर्मुखः सन्धिवशात् तत्र स इति रेफरूपेण श्रूयते। उच्चैर्मुखः इति उदाहरणं सिद्धं भवति। एवं खलु?
वार्तिकमेव इदं, परन्तु संख्या तु वार्तिकस्य न प्रदत्ता, भाष्यात् द्रष्टव्या अस्ति। अग्रे कथयति किम्? सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इति। इदमपि वार्तिकमेव। तत्र कथ्यते किम्? वार्तिकस्य पदच्छेदं पश्यामः, ततः वार्तिकार्थं कुर्मः, ततः वार्तिकस्य उदाहरणेषु प्रविशामः। मुख्यम् अतीव महत्त्वपूर्णं वार्तिकम् अस्ति। सप्तम्युपमानपूर्वपदस्य इति प्रथमं पदं वर्तते, षष्ठीविभक्तेः एकवचनं वर्तते। उत्तरपदलोपः इति प्रथमान्तं पदं वर्तते। च इति अव्ययपदं वर्तते। बहुव्रीहि समासविधायकम् इदं वार्तिकं, तत्र च उत्तरपदलोपव्यवस्था अपि एतेन उच्यते। सप्तमी च उपमानञ्च, सप्तम्युपमाने खलु। सप्तमी इति प्रत्ययसमुदायस्य नाम सप्तमी इति कृत्वा, प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति कृत्वा सप्तम्यन्तम् इति लभ्यते। अथवा तत्र सप्तम्यन्तः शब्दः अथवा सप्तम्यन्तं पदं किमपि तत्र विशेषणत्वेन अध्याहार्यं, सप्तमीति विशेष्यत्वेन, अतः तदन्तविधिः। अतः सप्तम्यन्तं, सप्तमी इत्यनेन सप्तम्यन्तम् अवगन्तव्यम्। इदानीम् अग्रे कथं विग्रहः कर्तव्यः अत्र इति चेत् तद्व्याख्यात्रा उच्यमानो वर्तते। किम्? सप्तम्यन्ते सहिते पूर्वपदे यस्य तत् सप्तम्युपमानपूर्वपदम्, एवं खलु। तस्य सप्तम्युपमानपूर्वपदस्य, एवं खलु। तत्र सप्तम्यन्तोपमानसहिते पूर्वपदे, तत्र सहिते इत्यस्य लोपः भवति। सप्तम्यन्तोपमानसहिते पूर्वपदे सप्तम्युपमानपूर्वपदे शाकपार्थिवादित्वात् सहिते इत्यस्य लोपः अवगन्तव्यः। ततः बहुव्रीहिः वक्तव्यः। किम्? सप्तम्यन्तोपमानसहिते पूर्वपदे यस्य तत् सप्तम्युपमानपूर्वपदम्, नाम तादृशं नाम तादृशी अवस्था, यस्याम् अवस्थायां पूर्वपदं सप्तम्यन्तं भवति अथवा उपमानपदं पूर्वपदं भवति। तस्य सप्तम्यन्तोपमानपूर्वपदस्य अथवा सप्तम्युपमानपूर्वपदस्य, एवं खलु। तस्य समस्तपदस्य पदान्तरेण बहुव्रीहिः वाच्यः इति एकः अर्थः। इति एकं वाक्यम्। अपरं च किमुक्तं तत्र? उत्तरपदलोपश्च इत्युक्तं वार्तिके। तेन किं? समस्तपदात्मके पूर्वपदे यदुत्तरपदं, समस्तपदेऽपि यत् पूर्वपदं वर्तते, तस्य पूर्वपदे तस्मिन् पूर्वपदे अपि यद् उत्तरपदं वर्तते, तस्य लोपश्च वक्तव्यः इत्यर्थः। तस्य उत्तरपदस्य लोपः भवति, विकल्पः नास्ति, नित्यतया एव लोपः भवति। सरलतया पुनः अवगन्तव्यं चेत् अत्र पूर्वपदं सप्तम्यन्तं भवति अथवा उपमानवाचकं भवति, उपमानं भवति, एवं खलु। तत्रापि
सप्तम्यन्तं यत् पूर्वपदं वर्तते ततः परः अपि कश्चन तत्र किञ्चन तत्र अन्यत् पदम् एकं भवति पूर्वपदे अपि नाम कस्यचित् अन्यस्य पदस्य निर्माणेन सह तत्र सप्तम्यन्तं भवति अथवा अन्यस्य पदस्य योजनेन तत्र उपमानवाचकं पूर्वपदं भवति तत्र उत्तरपदलोपः वक्तव्यः यथा अस्माभिः पूर्वं प्रपतित इत्यत्र पतित इत्यस्य लोपः कृतः खलु अपि च अविद्यमान इत्यत्र विद्यमान इत्यस्य लोपः कृतः खलु तादृशी एव काचित् अवस्था अत्र लप्स्यते सप्तम्यन्तात् परः कश्चन शब्दः अथवा सप्तम्यन्तात् परं किञ्चन पदं लप्स्यते एवं खलु तस्य लोपः भविष्यति एवमेव उपमानवाचकात् परं किञ्चन पदं लप्स्यते तस्य लोपः भविष्यति अपि च एकम् अन्यत् उत्तरपदं वर्तते तेन सह तत्तु प्रथमान्तं तेन सह तु समासः भविष्यति परन्तु पूर्वपदे एव तत्र उत्तरपदस्य लोपः वक्तव्यः तद् विस्तरेण उदाहरणे इतोपि स्पष्टी भविष्यति भवन्तः उदाहरणानि दृष्ट्वा पुनः वार्तिकार्थे चिन्तनं यदि करिष्यन्ति पूर्णतया विषयः स्पष्टतां यास्यति एतावदुक्त्वा अग्रे कथयति तत्र कथय किं तत्र सप्तम्यन्तसहितसमस्तपूर्वपदकं बहुव्रीहिम् उदाहरति उदाहरणमस्ति किं कण्ठे स्थः कालः यस्य सः कण्ठे कालः कथं कण्ठे स्थः इत्यस्य सिद्धिः जायते इति चेत् तत्र कण्ठे इति उपपदे कण्ठे इति सुबन्ते उपपदे स्था धातोः कप् प्रत्ययः भवति सुपि स्थः इत्यनेन का स्थितिः जायते उपपदसमासः समर्थव्यः किञ्चित् तत्पुरुषप्रकरणे अस्माभिः पठितः एव वर्तते का स्थितिः जायते कण्ठे कण्ठ ङि स्था क प्रत्ययस्य अ अवशिष्यते स्था इत्यत्र आतोलोपेटि च इत्यनेन आकारस्य लोपः भवति स्थ इत्येव अवशिष्यते स्थ अस्था इति आयाति खलु ततः उपपदसमासद्वारा तत्र कण्ठेस्थ इति साधयिष्यते परन्तु तदेव कण्ठे तिष्ठति इति कण्ठस्थः इति तस्य अलौकिकविग्रहः क्रियते यथा कुम्भं करोति कुम्भकारः इतिवत् कण्ठे तिष्ठति इति कण्ठेस्थः वदन्नेव अस्ति अग्रे उपपदसमासः उपपदमतिङ् इत्यनेन उपपदसमासो भवति तत्पुरुषप्रकरणे विस्तरेण तत्र महान् शास्त्रार्थः कृतः गतिकारकोपदानाम् इति च तत्र परिभाषा अपि पठिता भवतु तर्हि तत्र सुबोधातुप्रातिपदिकयोः इत्यनेन सुब्लुक् प्राप्तः भवति परन्तु अमूर्धमस्तकात् स्वाङ्गादकामे इत्यनेन सूत्रेण सप्तम्याः अलुक् सप्तमी न लुप्यते एवं खलु अतः कण्ठे इति ङि तथैव तिष्ठति ङि इति सप्तमी तथैव तिष्ठति गुणे सति कण्ठे इति लभ्यते अतः कण्ठेस्थ इति समस्तपदम् आयाति तस्य कालशब्देन बहुव्रीहिः समासः भवति इत्यनुवादः इति वार्तिकस्य अर्थः यद्यपि अनुवादः कुतः नाम अयं समासः तु अनेकमन्यपदार्थ इत्यनेनैव सिद्ध्यति खलु कुतः कण्ठेस्थः इति पदं तत्र प्रथमान्तं वर्तते अपि च कालः इत्यपि प्रथमान्तं वर्तते परन्तु एतेन वार्तिकेन किं कृतम् एतेन वार्तिकेन उत्तरपदस्य लोपः कृतः नाम पूर्वपदे अपि उत्तरपदं यद् वर्तते स्थः इति तस्य लोपः कृतः एवं खलु तस्य कालशब्देन बहुव्रीहिः इत्यनुवादः सुपो लुक् सुपान् लुक् भवति ततः अग्रे कथयति तत्र कण्ठस्थ इत्येतद् बहुव्रीहेः पूर्वपदं
सप्तम्यन्तपदसहितं तच्च सप्तम्यन्तपदसहितं वर्तते। विग्रहः कथं कृतः तत्र सप्तम्यन्तोपमानसहिते पूर्वपदे इति। नाम पूर्वपदं सप्तम्यन्तसहितं भवति अथवा उपमानसहितं भवति। प्रकृते पूर्वपदं सप्तम्यन्तसहितं वर्तते। किं तत्र सप्तम्यन्तं कण्ठे, पूर्वपदं किं कण्ठे स्थः इति, तच्च सप्तम्यन्तसहितं वर्तते। तस्मिन् यदुत्तरं स्थ इति, स्थ इत्येतत् तस्य लोपः वाचनिकः, तस्य लोपः एतेन वार्तिकेन भवति इत्यर्थः। एवं खलु? कथयति अग्रे, कण्ठे कालः इति सप्तम्यन्तपदघटितसमासगर्भः बहुव्रीहिः इति। तदवयवभूतसप्तम्याः अमूर्धमस्तकात् समाङ्गातगामे इत्यनेन अलुक्, नाम तेन अलुक् भवति इति उक्तमेव पूर्वम्। अतः कण्ठे कालः इति सिद्ध्यति इत्यर्थः। कण्ठेस्थः कालः नाम कण्ठे तिष्ठति कालः यस्य सः कण्ठे कालः भवति, तत्र स्थः इत्यस्य लोपः भवति। केन? एतेन। केन? सप्तम्युपमानपूर्वपदस्य उत्तरपदलोपश्चेति इत्यनेन वार्तिकेन इत्यर्थः। इति तु सप्तम्यन्त सहित पूर्वपदस्य प्रथमान्तस्य अन्येन प्रथमान्तेन सह उदाहरण बहुव्रीहेः उदाहरणं दृष्टम्। तत्र च विशिष्टा व्यवस्था अपि काचित् अवलोकिता। इतः परम् अस्माभिः उपमानसहित समस्तपूर्वपदकस्य उदाहरणं बहुव्रीहेः उदाहरणं द्रक्ष्यते। तच्च वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्य अधुना अत्रैव मङ्गलं कुर्मः। कृतान् विचारान् यदि सूक्ष्मतया विचारयामः तर्हि उत्तरोत्तरं निश्चयेन स्फुटता जायते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। शुभदिनम्।